त्रिषष्टितमः सर्गः सम्पातिपक्षप्ररोरः एतैरन्यैश्च बहुभिः वाक्यैर्वाक्यविदां वरः मां प्रशस्याभ्यनुज्ञाप्य प्रवृत्तः स स्वमाश्रमं कन्दरात्तो विसर्पित्वा पवर्तस्य शनैश्शनैः अहं विन्ध्यं समारुह्य भवतः प्रतिपालय अद्यत्वे तस्य कालस्य साग्रं वर्षशतं गतं देशकालप्रतीक्षोऽस्मि हृदि कृत्वा मुनिर्वचः महाप्रस्थानमासाद्य स्वर्गते तु निशाकरे मान्निर्दहति सन्तापो वीतकैर्बहुभिर्वृतम् उत्थितां मरणे बुद्धिं मुनिर्वाक्यैर्निवर्तये बुद्धिर्या तेन मे दत्ता प्राणानां रक्षणायतो सा मे पनयते दुःखं दीप्ते वाग्निशिखातमः बुद्ध्यता च मया वीर्यं रावणस्य दुरात्मनः पुत्रः सन्दर्चितो वाग्भिः न त्राता मैथिली कथम् तस्या विलपितं श्रुत्वा तौ च सीता विना कृतौ न मे दशरथस्नेहात् पुत्रेणोत्पादितं प्रियं तस्य त्वेवं ब्रुवाणस्य सम्पातेर्वानरैः सह उत्पेततुस्तदा पक्षौ समक्षं मनचारिणाम् स दृष्ट्वा स्वां तनुं पक्षैरुद्गतैररुणच्छदैः प्रहर्षमतुलं लेभे वानरांश्चेदमब्रवीत् ऋषेर्निशाकरस्यैव प्रभावादमिमात्मनः आदित्यरश्मिर्निर्दग्धो पक्षौ मे पुनरुत्थितौ यौवने वर्तमानस्य ममासीत्यः पराक्रमः तमेवाद्यानुगच्छामि बलं पौरुषमेव च सर्वथा क्रियतां यत्नः सीतामधिगमिष्यथ पक्षालाभो ममायां वहासिद्धिप्रत्ययकारकः इत्युक्त्वा स हरीन् सर्वान् सम्पातिः पतिकोत्तमः उत्पपातगिरे शृङ्गा जिज्ञासुः कखमाङ्गतिं तस्य तद्वचनं श्रुत्वा प्रीतिसंहृष्टमानसाः बाभोवुर्हरिशार्दूला विक्रमाभ्युध्ययोन्मुखाः अथ पवनसम्माना विक्रमाः प्लवगवराः प्रतिलब्धपौरुषाः अभिजितमभिमुखां निशं ययुर्जनकसुता परिमार्गणोन्मुखाः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे सम्पातिपक्षप्ररोरः नाम त्रिषष्टितमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।